Namaste devotees. A Sankashtahara Chaturthi like this comes only once or twice a year because this Sankashtahara Chaturthi has come on Tuesday and Tuesday is the day to worship Lord Ganesha. The name of this Sankashtahara Chaturthi is Angaraka Sankashtahara Chaturthi. So, I have chanted a very powerful Lord Ganesha mantra told by Lord Ganesha himself. By listening to this mantra today with devotion for 108 times each in the morning and evening, devotees will get whatever they want. Sankashta, that is, difficulties and problems will be removed and enormous wealth will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Gam Ganapataye Namaha. भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव। पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदं भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा।